अत बहुरूपत्वात् वा बहुरूपत्वात् वा स्थावरजंगमरूपेण स्थावरजंगमरूपेण एकाठी रहिब स्थावरजंगमरूपेण विपरिणामः विपरिणामः गोटे शब्द स्थावरजंगमरूपेण विपरिणामः विपरिणामः का पुनच्छेद देगी ता कार्य कारण वशात मैं जो कहूँ पुनच्छेद दौच ता बाद दौ न हाँ कार्य कारण वशात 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 माने कार्य कारण हेतुरु कार्य कारण वशात एकस्य आत्मनः बहुविधं रूपं एकस्य आत्मनः बहुविध रूपं ऋषिभिः स्तूयते ऋषिभिः स्तूयते स्त दीर्घोकार स्तूयते है तापर 3 नंबर पॉइंट प्रकृति सार्वनाम्न्यात् च बही देखिकिना लिखिब ठीक ठीक प्रकृति सार्वनाम्न्यात् च प्रकृति सार्वनाम्न्यात् 351 पृष्ठ अच्छी प्रकृति सार्वनाम्न्यात् च न कदापि अदेवताः देवतावत् अदेवताः पढ़िब जाइकिना वृत्ति सब नहले तमर से भूल सब रहिब अदेवताः देवतावत् स्तूयन्ते स्तूयन्ते महान एव आत्मा विश्वरूपः इति स्तूयते विश्वरूपः इति स्तूयते न संज्ञा सर्वनाम कहले कौन आगे लिखा न संज्ञा सर्वत्वेन नाम इति सर्वनाम पुनश्च तस्य भावः सर्वनामन्यम तस्य भावः सर्वनामन्यम म तले न ज्यफला एवं महलत सर्वनामन्यम तस्मात् सर्वनामन्यात् लाइन रे सर्वनामन्यात् अच्छी तेणु मुझे कहूँ से केमती है सर्वनामन्यात् जस्मात् महाभाग्यात् देवतात्मा सर्वत्वेन स्तूयते देवतात्मा सर्वत्वेन स्तूयते तस्मात् न कापि अदेवता वर्तते न कापि अदेवता वर्तते तस्मात् न कापि
केही भी अदेवता नहीं, न कापि अदेवता वर्तते, न कापि अदेवता वर्तते। अतः हरिरोहित हरिरोहित हरित हरिरोहित हरित आदीनाम अश्वानाम न मनुष्य अश्ववत् न मनुष्य अश्ववत् अश्ववत् ग्रहणं भवति ग्रहणं भवति। जतो हि मनुष्य धर्म विपरीतः, जतो ही माने जेहेतु, जतो ही मनुष्य धर्म विपरीतः देवता धर्मः, मनुष्य धर्म विपरीतः देवता धर्मः। मनुष्याः अनैश्वर्याः, मनुष्याः अनैश्वर्याः तथा देवताः ऐश्वर्यवन्तः। ऐश्वर्य ऐ केमती लिखुच ए ऐ ओ औ ऐश्वर्यवन्तः। ऐश्वर्य ऐश्वर्या राय कहले ठीक लिखिबो एबे नहीं ना भूल हेनी तो केबे एठी कहीं भूल होची देवता ना पाखे ऐश्वर्य डेला बेलू। हाँ ऐश्वर्यवन्तः ऐश्वर्यवन्तः है। हाँ तापरे नंबर केते 4 इतरेतर इतरेतर जनमानः इतरेतर जनमानः बहिरे अच्छे देखिए लिखिब पूर्णच्छेद देकी इतरेतर प्रकृतयः जहाँ लिखाई बहिरे सेमतिका लिखिब। ऐश्वर्य कारणात् देवाः परस्परस्य जनकाः परस्परस्य जनकाः तथा अंगजाः अंगज माने पुत्र बा पुत्राः बोली ब्राकेट रे लिखि पार। अपि भवितुम् अर्हन्ति अपि भवितुम् अर्हन्ति अर्हन्ति माने योग्य अर्हन्ति अर्हन्ति केमती लिखिब हरे अंति औ कण अर्हन्ति। परंतु मनुष्याणां प्रसंगे पिता पुत्रं जनयति पिता पुत्रं जनयति। अतः पिता प्रकृतिः पुत्रं जनयति। कर्ता कर्म क्रिया पढ़ व्याकरण बही पढ़ हाईस्कूल व्याकरण नल हब नहीं। पिता पुत्रं जनयति अतः पिता प्रकृतिः समस्ते समस्ते पढ़िया दरकार। हाईस्कूल व्याकरण बही सब बेले मुहर रहा दरकार अभ्यास रहा दरकार तेबे जाइए संस्कृत लेखा ठीक है। अतः पिता पुत्रं जनयति अतः पिता प्रकृतिः इच्छन् अपि पुत्रः पितरं जनयितुम् इच्छन् अपि इच्छा करी मध्य इच्छन् अपि पुत्रः पितरं जनयितुम् हाँ
कौट आउ थरे कौठु आउ थरे को इच्छन अपि पुत्रः इच्छा करी मध्य पिता बापा को जन्म दे परिबनी ए कथाटा को बुझ तमे खाली मेसीन भलिया हुओ नहीं हैला ए कथाटा को संस्कृत रे केमति लिखिबो सेइथि से सामर्थ्यर विकास घटाओ तुमे केमति लिखि परिबो हैला इच्छन अपि पुत्रः पितरं जनयितुं न शक्नोति जनयितुं न शक्नोति जनयितुं न शक्नोति पिता पुओ इच्छा कले बापा को जन्म दे परिबनी न शक्नोति परंतु देवानां कृते एतत् भवति यथा क करके तल को लेख हाइफेन देके तले क करके लेख तीनटा दृष्टांत अच्छी तीनटा जाक लेख क आगे त्वग्नेः तू अग्नेः संधि त्वग्नेः सूर्यो अजायत वही देखिए ठीक ठीक लिखियो वही रे लिखाई दुर्गाचार्य वृत्ति भितर त्वग्नेः सूर्यो अजायत अर्थात अग्नेः सूर्यः जायते अर्थात अग्नेः सूर्यः जायते इति अग्नेः सूर्यः जायते इति पूर्णच्छेद अपि च सेथिरे अपि च पुणि एषः प्रातः प्रसूवति एषः प्रातः प्रसूवति पूर्णच्छेद देकिना प्रसूवति एषः अग्निः एषः आदित्यः प्रातः काले अग्निं प्रसूवति अतः सायंकाले सूर्यात् अग्निः जायते सायंकाले सूर्यात् अग्निः जायते तथा प्रातःकाले अग्नेः सूर्यः जायते अग्नेः सूर्यः जायते इति प्रातःकाले अग्नेः सूर्यः जायते इति अग्नेः सूर्यः जायते इति हैला ख लेख एवं अग्नेः नादः इन्द्रः तथा अरणिमन्थनकाले बलात् इन्द्रात् अरणिमन्थनकाले बलात् इन्द्रात् अग्निः जातः भवति ग तृतीय दृष्टान्त अदितेः दक्षः पुनः दक्ष्यात् अदितिः इति
मंत्रवर्णनं प्राप्यते मंत्रवर्णनं गोटे शब्द वर्णनं प्राप्यते अतः तळको लेख अतः मनुष्यवत् देवतानां परिगणना मनुष्यवत् देवतानां परिगणना न कर्तव्या देवतानां परिगणना न कर्तव्या नेक्स्ट पॉइंट 5 नंबर पॉइंट कर्मजनमानः 5 नंबर पॉइंट कर्मजनमानः मेधावी शिष्यः पृच्छति किमर्थम् ईश्वराः सन्तः अपि किमर्थम् ईश्वराः सन्तः अपि पृच्छति किमर्थम् ईश्वराः सन्तः अपि देवाः जायन्ते इति सन्तः अपि देवाः जायन्ते इति है ना देवाः जायन्ते इति अस्य उत्तरे आचार्यः वदति कर्मजनमानः कर्मणे निमित्तार्थ चतुर्थी कर्मणे जन्म येषां ते कर्मजनमानः येषां ते कर्मजनमानः लोकसकलस्य कर्मफलसिद्धये सकलस्य एकाठी गोटे शब्द कर्मफलसिद्धये अग्निवायुसूर्यरूपाः देवाः सूर्यरूपाः गोटे शब्द हब अग्निवायुसूर्यरूपाः गोटे शब्द अग्निवायुसूर्यरूपाः देवाः जायन्ते पुनः महेश्वर्यस्य प्रख्यापनाय प्रख्या इति खरे जे फला प्रख्यापनाय प्रकाशाय वा देवतानां उत्पत्तिः प्रख्यापनाय प्रकाशनाय वा देवतानां उत्पत्तिः है पुनः तापर नेक्स्ट पॉइंट 6 नंबर पॉइंट आत्मजनमानः असौ एक आत्मा एक आत्मा करो ना एक आत्मनः काटि दियो
काटिकी आउ थे लेख एक आत्मन ये विग्रह वाक्य देना एक आत्मन आम लिखा किंतु एक आत्मन जन्म जेषां ते एक आत्मन जन्म जेषां ते जन्म जेषां ते आत्मजन्मानः ते आत्मजन्मानः अतः सर्वे स्थावरजंगमात्मिकाः जंगमात्मिकाः जंगमात्मिकाः चराचराः एकस्य आत्मनः परिप्रकाशाः एकस्य आत्मनः परिप्रकाशाः जगत्सर्जनकाले एते भावरूपाः तथा प्रलयकाले एते आत्मनि विलीनाः व लर् दीर्घै न विलीनाः भवन्ति एकस्य आत्मनः समग्रं जगत् अंगभूतं भवति समग्रं जगत् अंगभूतं भवति देवताः जोगेन इच्छानुसारं संकल्पानुसारं वा कार्यकारणवशात् महेशोर्ज्यात् विविधानि रूपाणि धारयन्ति अतः न किंचित अपि अनीश्वरं वर्तते अनीश्वरं नारे दीर्घैकारे ठी अनीश्वरं वर्तते तळको आ गोटे दीधाड़ी निष्कर्षे उच्यते निष्कर्षे माने कंक्लूजन उपसंहार निष्कर्षे उच्यते एकस्य एव आत्मनः रथः अश्वः एकस्य एव देवतात्मनः कर दिया खाली आत्मनः जो कल नहीं ता पूर्व देवतात्मना आगे कर आत्मा पूर्व देव लगाओ एकस्य देवात्मनः वा देवतात्मनः रथः अश्वः आयुधं
इति सर्वम् इति सर्वम् अंशभूतम् अंशभूतम् माने अंशविशेष अंशभूतं भवति अतः एतदर्थम् अतः दिथर हो जाउछि तेणु एतदर्थं मंत्रेषु एतत् सर्वं स्तूयते बुझेला सरिला यूनिट 1 अक्षरशः शब्दशः आउ लेखाशः सब सहरे सरिला नेक्स्ट आसंता काली आम यूनिट 2 को जीवा है।